अष्टकं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अद्दसि पुष्पसङ्काशम् आरणोकुलशोभितं रत्नकङ्कणकेयूरं कृष्णं वन्दे जगद्गुरुम्। कुटिलालकसंयुक्तं पूर्णचन्द्रनिभारणं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुम्। रगन्तसंयुक्तं चारु आसं सतिभुजं बर्हिपिञ्चावसूडाङ्गं कृष्णं वन्दे जगद्गुरुम्। उत्फुल्लपद्मपत्राक्षं नीलजीमूलसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुम्। केलिसंयुक्तं पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुम्। गोपिकानां कुङ्कुमाङ्कितपक्षं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुम्। साङ्गमनोलक्ष्कं वनमालाविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुम्। कृष्णाष्टौ इदं पुण्यं राजरुद्राय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यन्ति। லைக் பண்ணுங்கள், ஷேர் பண்ணுங்கள், மறக்காம பெல் பட்டனை கிளிக் பண்ணுங்கள்.